पुरुषो ह वै नारायण कामयत प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रावसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः वा पृथिव्यौश्च नारायणः कालश्च नारायणः ईशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्ने ब्राहरे नम इति पश्चात् नारायणायेतु परिष्टा ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरम् पदमध्येति अनप्रभ्रव सर्वमायुरेति विन्दते प्राजापत्यगुं राजस्पोषं गौपत्यम् ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद त्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकदा समभरत्तदे तदोमिति यमुक्त्वामुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठ भुवन लोकं गमिष्यति असिदं परं पुण्डरीकं विज्ञानगणम् तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणम् कारणरूपमकार परब्रह्मो एतदथर्वशिरो यो धीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति आद्यन्दिनमादित्याभिमुखो धीयान पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेद पारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति